ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವುದು ಗುರುರಾಜರ ಒಂದು ಅಪರೂಪದ ಹಾಗೂ ವಿಶೇಷ ಮಂತ್ರ. ಯಾಕಂದ್ರೆ ಈ ಮಂತ್ರವನ್ನು ಸ್ವತಃ ರಾಘವೇಂದ್ರಾರ್ಯ ಗುರುರಾಜರೇ ರಚಿಸಿದ್ದು. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಗುರುರಾಯರು ತುಂಬಾ ಬೇಗ ಫಲ ಕೊಡ್ತಾರೆ. ಈ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಸಮಸ್ತ ದೋಷರಾಶಿ ಪರಿಹಾರವಾಗ್ತದೆ. ಶ್ರೀರಾಮದೇವರ ಕೃಪಾ ಕಟಾಕ್ಷ ಸದಾ ನಮ್ಮ ಮೇಲೆ ಇರ್ತದೆ. ವಾಕ್ಚಾತುರ್ಯತೆ ಹೆಚ್ಚುತ್ತದೆ. ಇದರಿಂದ ಜನರು ನಿಮ್ಮ ಕಡೆ ಆಕರ್ಷಿತರಾಗ್ತಾರೆ ಮತ್ತು ಜನರೊಂದಿಗೆ ನಿಮ್ಮ ಸಂಬಂಧ ಮಧುರವಾಗಿರ್ತದೆ. ಹಾಗೂ ನೀವು ವ್ಯಾಪಾರ ಮಾಡುವವರಾದ್ರೆ ನಿಮಗೆ ವ್ಯಾಪಾರದಲ್ಲಿ ವೃದ್ಧಿಯಾಗ್ತದೆ, ಕೋಪ ಕಡಿಮೆಯಾಗ್ತದೆ, ಸಿರಿ ಸಂಪತ್ತು ವೈಭವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮತ್ತು ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ಹೆಚ್ಚಾಗ್ತದೆ. ಗುರುರಾಜರ ಈ ಅಪರೂಪದ ವಿಶೇಷ ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ಒಂದು ಮುಖ್ಯವಾದ ವಿಷಯ ತಿಳ್ಕೊಳ್ವಾ. ಇದು ನಿಮ್ಮಲ್ಲಿ ತುಂಬಾ ಜನರಿಗೆ ಗೊತ್ತಿರ್ಲಿಕ್ಕಿಲ್ಲ. ನಿಮ್ಮಲ್ಲಿ ತುಂಬಾ ಜನ ಮಂತ್ರಾಲಯಕ್ಕೆ ಹೋಗಿ ಗುರುರಾಜರ ಬೃಂದಾವನ ನೋಡಿರ್ಬೋದು. ಆದರೆ ನಿಮಗೆ ಈ ಬೃಂದಾವನವನ್ನು ಯಾವ ಕಲ್ಲಿನಿಂದ ಮಾಡಿರುವುದು ಅಂತ ಗೊತ್ತಿರ್ಲಿಕ್ಕಿಲ್ಲ. ಆ ಕಲ್ಲನ್ನು ಆಯ್ಕೆ ಮಾಡಿದ್ದು ಸ್ವತಃ ಗುರುರಾಜರೇ. ಯಾಕಂದ್ರೆ ಆ ಕಲ್ಲಿನ ಮೇಲೆ ಸಾಕ್ಷಾತ್ ಶ್ರೀರಾಮದೇವರೇ ಕೂತ್ಕೊಂಡಿದ್ರು. ಹಾಗಾಗಿ ಮುಂದಿನ ಸಲ ಮಂತ್ರಾಲಯಕ್ಕೆ ಹೋದಾಗ ಗುರುರಾಜರ ಬೃಂದಾವನ ನೋಡುವಾಗ ಗುರುಗಳ ಜೊತೆ ಶ್ರೀರಾಮದೇವರನ್ನು ಕೂಡ ನೆನಪಿಸಿಕೊಳ್ಳಿ. ಹೀಗೆ ಮಾಡೋದ್ರಿಂದ ಗುರುರಾಯರ ಜೊತೆ ಶ್ರೀರಾಮದೇವರ ಆಶೀರ್ವಾದವೂ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇದು ಗುರುರಾಯರ ಕೈಬರಹದ ಫೋಟೋ. ಭಕ್ತಿಯಿಂದ ನೋಡಿ ಗುರುರಾಜರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಆಮಲಕಿ ಏಕಾದಶಿ ಯಾವ ಮಾಸದಲ್ಲಿ ಬರುತ್ತದೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ಫಾಲ್ಗುಣ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮೋಹನ್ ಕಿಣಿ. ಮೋಹನ್ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗುರುರಾಜರ ಬೃಂದಾವನದ ಬಣ್ಣ ಯಾವುದು? ಎ ಬಿಳಿ, ಬಿ ಕಪ್ಪು, ಸಿ ಕೇಸರಿ, ಡಿ ಹಳದಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಗುರುರಾಜರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಗುರುರಾಜ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ ವಿದ್ವತ್ಪರಿಜ್ಞೇಯ ಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತ ಭವ್ಯಶೇಷಃ. ನಿರಸ್ತದೋಷೋ ನಿರವದ್ಯವೇಷಃ ಪ್ರತ್ಯರ್ಥಿ ಮೂಕತ್ವ ನಿದಾನ ಭಾಷಃ। विद्वत्परिज्ञेय महाविशेषो वाग्वैखरी निर्जितभव्यशेषः। निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः। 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 विद्वत्परिज्ञेयमहाविशेषो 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 वाग्वैखरी निर्जितभव्यशेषः। निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः। ವಿದ್ವತ್ಪರಿಜ್ಞೇಯಮಹಾವಿಶೇಷೋ ವಾಗ್ವೈಖರಿ ನಿರ್ಜಿತಭವ್ಯಶೇಷಃ. ಧನ್ಯವಾದಗಳು.